गणेशस्तोत्रम् प्रणम्य शिरसा देवम् गौरीपुत्रम् विनायकम् भक्तावासं स्वरेण् नित्यम् कामार्थसिद्धये प्रथमम् वक्रतुण्डम् च एकदन्तम् द्वितीयकम् तृतीयम् कृष्णपिङ्गाक्षम् गजवक्त्रम् च वूर्धकम् लम्बोदरम् पञ्चमम् च षष्ठम् विकटमेव च सप्तमम् विघ्नराजेन्द्रम् धूम्रवर्णम् तथाष्टकम् नवमम् बालचन्द्रम् च दशमम् तु विनायकम् एकादशम् गणपतिम् द्वादशम् तु गजाननम् द्वादशैतानि नामानि त्रिसन्ध्यम् यः पठेन्नरः नर विघ्नपयम् तस्य सर्वसिद्धिकरं प्रभो विद्यार्ची लभते विद्या धनार्ची लभते धनं पुत्रार्ची लभते पुत्रा मोक्षार्ची लभते गतिं जमे गणपति स्तोत्रं षड्भिर्मासैः फलम् लभे संवत्सरेण सिद्धिम् च लभते संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः